श्री गणपति स्तोत्रम श्री गणेशाय नमः प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्वरे नित्यं आयुकामाथ सिद्धये प्रथमवक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयकृष्णं पिङ्गाक्षं गजमुखं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेत्रं धूर्णपर्ण तथाष्टमं नवभालचन्द्रं च दशभक्तुविनायकम् एकादशं गणपतिं द्वादशैतु गजाननं द्वादशैतानि रामानि तसङ्गं पठेनरः न चित्रवर्य तस्य सर्वसिद्धिकरं प्रभो विद्याधीलवते विद्याधनाधीलवते धनं पुत्राधीलवते पुत्रात् मूषाधीलवते गतिं जपेद् गणपति स्तोत्रं शर्वीर्भासे फलव्लविन् सौवत्सरेण सिद्धिं च लहते नाथ संशयः अष्टं रोभागनेभ्रश्च लिखित्वा या समर्पये तस्य विधा भवे सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे संकटनाशनना श्रीगणपतिस्तोत्रं सम्पूर्णम्।